ॐ अथ श्री सुदर्शनकवचम्। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद। सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारदुवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं। सौदर्शनं तु कवचं दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् तथा स्मृतम्। सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते। आम्रेजं शक्तिं रक्तोक्ता ह्रीङ्क्लीं कीलकमिष्यते। शिरः सुदर्शनः पातु ललाटं चक्रनायकः। घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम। सहस्रारः श्रुतिं पातु कपोलं देववल्लभः। विश्वात्मा पातु मे वक्त्रं जिह्वा विद्यामयो हरिः। कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः। भुजौ मे पातु विजयी करौ कैटवनाशन। षड्कोणसंस्थिता पातु हृदयं धाम मामकम्। मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम्। सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः। सोमसूर्याग्निनयनः पुरो पातु च मामको। ह्वीयं पातु महामायः जानुनी तु जगत्पतिः। जङ्गे पातु ममाजस्त्रम् अहिर्बुध्न्यः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः। सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः। य इदं कवचं दिव्यं परमानन्ददायिनं। सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः। तस्यार्थसिद्धिविपुला परस्था भवति ध्रुवम्। कुष्माण्डचण्डभूताद्यः ये च दुष्टः गृहाः स्मृतः। लायन्ते निचमं पीतः वरमण्यस्यो प्रभावतः। पुष्टापरस्मारगुल्माद्यः व्याधयः कर्महेतुकः। नश्यन्ते तन्मन्त्रिताम्बुपानात् सप्तदिनावधि। अनेन मन्त्रितास्मृणां तुलसीमूलसंस्थिताम्। ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद। सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारदुवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं। सौदर्शनं तु कवचं दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् तथा स्मृतम्। सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते। आम्रेजं शक्तिं रक्तोक्ता ह्रीङ्क्लीं कीलकमिष्यते। शिरः सुदर्शनः पातु ललाटं चक्रनायकः। घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम। सहस्रारः श्रुतिं पातु कपोलं देववल्लभः। विश्वात्मा पातु मे वक्त्रं जिह्वा विद्यामयो हरिः। कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः। भुजौ मे पातु विजयी करौ कैटवनाशन। षड्कोणसंस्थिता पातु हृदयं धाम मामकम्। मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम्। सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः। सोमसूर्याग्निनयनः पुरो पातु च मामको। ह्वीयं पातु महामायः जानुनी तु जगत्पतिः। जङ्गे पातु ममाजस्त्रम् अहिर्बुध्न्यः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः। सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः।
य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिविपुला करस्था भवति ध्रुवम्। कुष्माण्डचण्डभूताद्यः ये च दुष्टः गृहा स्मृतः लायन्ते निचमं पीतः वरमण्यस्यो प्रभावतः कुष्ठापरस्मारगुल्माद्यः व्याधयः कर्महेतुकः नश्यन्ते तन्मन्त्रिताम्बुपानात् सप्तदिनावधि अनेन मन्त्रितास्मृन्नां तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् तथा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते आम्रेजं शक्तिं रक्तोक्ता ह्रीं क्रों कीलकमिष्यते शिरः सुदर्शनः पातु ललाटं चक्रनायकः घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम सहस्रारः श्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वा विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटवनासन षड्कोणसंसिता पातु हृदयं धाम मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः सोमसूर्याग्निनयनः उरु पातु च मामको ह्वीयं पातु महामायः जानुनी तु जगत्पतिः जङ्गे पातु ममाजस्त्रम् अहिरबुधन्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिविपुला करस्था भवति ध्रुवम्। कुष्माण्डचण्डभूताद्यः ये च दुष्टः गृहा स्मृतः लायन्ते निचमं पीतः वरमण्यस्यो प्रभावतः कुष्ठापरस्मारगुल्माद्यः व्याधयः कर्महेतुकः नश्यन्ते तन्मन्त्रिताम्बुपानात् सप्तदिनावधि अनेन मन्त्रितास्मृन्नां तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् तथा स्मृतं सुदर्शनमहाविष्णुर्देवता सम्प्रचक्षते आम्रेजं शक्तिं रक्तोक्ता ह्रीं क्रों कीलकमिष्यते शिरः सुदर्शनः पातु ललाटं चक्रनायकः घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम सहस्रारः श्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वा विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटवनासन
षड्कोणसंस्थिता पातु हृदयं धाम मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः सोमसूर्याग्निनयनः पुरो पातु च मामको वीयं पातु महामायः जानुनी तु जगत्पतिः जङ्गे पातु ममाजस्त्रम् अहिरबुधन्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिविपुला परस्था भवति ध्रुवम् कुष्माण्डचण्डभूताद्यः ये च दुष्टः गृहा स्मृतः लायन्ते निचमं पीतः वर्मण्यस्यो प्रभावतः पुष्टा परस्मारगुल्माद्यः व्याधयः कर्महेतुकः नश्यन्ते तन्मन्त्रिताम्बु पानाच्चप्तदिनावधि अनेन मन्त्रितास्मृन्नां तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः नारदुवाच शृणुष्वेह द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् तथा स्मृतं सुदर्शन महाविष्णुर्देवता सम्प्रचक्षते आम्रेजं शक्तिं रक्तोक्ता ह्रीङ्क्रों कीलकमिष्यते शिरः सुदर्शनः पातु ललाटं चक्रनायकः घ्राणं पातु महादैत्य रिपुरव्यादृशौ मम सहस्रारः श्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वा विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्दौ दिव्यायुधेश्वरः भुजौ मे पातु विजयी करौ कैटवनासन षड्कोणसंस्थिता पातु हृदयं धाम मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वायुधमयः पातु कटिं श्रोणिं महाद्युतिः सोमसूर्याग्निनयनः पुरो पातु च मामको वीयं पातु महामायः जानुनी तु जगत्पतिः जङ्गे पातु ममाजस्त्रम् अहिरबुधन्यः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरञ्जयः सकलायुधसम्पूर्णः निखिलाङ्गं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनं सौदर्शनमिदं यो वै सदा शुद्धः पठेन्नरः तस्यार्थसिद्धिविपुला परस्था भवति ध्रुवम् कुष्माण्डचण्डभूताद्यः ये च दुष्टः गृहा स्मृतः लायन्ते निचमं पीतः वर्मण्यस्यो प्रभावतः पुष्टा परस्मारगुल्माद्यः व्याधयः कर्महेतुकः नश्यन्ते तन्मन्त्रिताम्बु पानाच्चप्तदिनावधि अनेन मन्त्रितास्मृन्नां तुलसीमूलसंस्थितां ललाटे तिलकं कृत्वा मोहयेत्रिजगन्नरः इति श्री भृगुसंहितोक्त श्री सुदर्शन कवचं सम्पूर्णम्।